మహాలక్ష్మీదేవి అవతారంగా కొలువబడే తల్లి ఆండాల్ లేక గోదాదేవి అట్టి దేవి యొక్క మహిమాన్వితమైన గోదాదేవి అష్టోత్తరం లేక గోదా అష్టోత్తర శతనామావళి అని కూడా చెప్పవచ్చు ఈ అష్టోత్తరం ప్రతినిత్యము పఠించుట వల్ల సిరి సంపదలు పెరగటమే కాక విష్ణు కటాక్షం సైతం లభిస్తుందని పెద్దల మాట శ్రీ వైష్ణవ సంప్రదాయంలో గోదాదేవికి ఎంతో ప్రాముఖ్యత ఉంది పన్నెండు మంది ఆళ్వార్లో ఒక్కరైన గోదాదేవి విష్ణుభక్తిని భక్తిని దిశలా వ్యాపింపజేసేందుకు ఎంతగానో కృషి చేశారు ధనుర్మాసంలో సంప్రదాయాన్ని అనుసరించి ఎందరో వైష్ణవులు ప్రతిరోజు గోదాదేవిని పూజిస్తూ తిరుప్పావై పఠనం చేస్తారు అట్టి పూజా సమయములలో గోదాదేవిని ప్రార్థించేందుకు ఎందరో భక్తులు గోదా అష్టోత్తరంలోని నూట ఎనిమిది నామాలను పఠిస్తుంటారు గోదా అష్టోత్తరం లేదా అష్టోత్తర శతనామవళిలోని నామములు ఈ దేవిని విశేషముగా కీర్తిస్తూ బోధిస్తూ గోదాదేవి వైభవమును తిని గుణగణాలను మరెన్నో విమర వివరములను विवरिस्तु सागुतटाय ॐ रङ्गनायक्ये नमः ॐ गोदायै नमः ॐ विष्णुचित्तात्मजाये नमः ॐ सत्सत्यये नमः ॐ गोपीवेषधराय नमः ॐ देव्यै नमः ॐ भूसुतायै नमः ॐ भोगशालिन्ये नमः ॐ तुलसीकाननोद्भूतायै नमः ॐ श्रन्विपुरवासिन्ये नमः ॐ भट्टनाथ प्रियकत्ये नमः ओम श्री कृष्ण हित भोगिन्ये नमः ओम आमुक्तमाल्यदाये नमः ओम बालाये नमः ओम रंगनाथ प्रियाये नमः ओम पराये नमः ओम विश्वम भराये नमः ओम कलालापाये नमः ओम यतिराज सहोदर्ये नमः ओम कृष्णानुकर्ताये नमः ओम नमः सुलभश्रीये नमः ओं सुलक्षणाये नमः ओ लक्ष्मी प्रिय सखे नमः नम श्यामाये नमः नम दयांचित दयांचित्रृगलाय नमः ॐ पल्गुण्याविर्विभवाय नमः ॐ रम्याय नमः ॐ धनुर्मा नमः ॐ चम्पकाशोगपुन्नागमालती विलसकचाय नमः ॐ आकारत्रयसम्हन्नाय नमः ॐ पदाश्रिताये नमः ॐ श्रीमदाष्टाक्षरीमन्त्रराजस्य स्थित मनोरथायै नमः ॐ मोक्षप्रधाननिपुणाय नमः ॐ मनुरत्नताधिदेवताय नमः ॐ ब्रह्मण्याय नमः ॐ लोकजनन्ये नमः ॐ लीलामानुषस्वरूपिण्यै नमः ॐ ब्रह्मज्ञानप्रदायै नमः ॐ मायायै नमः ॐ सच्चिदानन्दविग्रहायै नमः ॐ महापतिव्रतायै नमः ॐ विष्णुगुणकीर्तनलोलोपाय नमः ॐ प्रसन्नार्तिहराय नमः ॐ नित्यायै नमः ॐ वेदसौदविहारिण्यै नमः ॐ मञ्जुर्ये नमः ॐ मञ्जुभाषिण्ये नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्ताय नमः ॐ वेदान्तद्वयबोधिन्ये नमः ॐ सुप्रसन्नाये नमः ॐ भगवत्ये नमः ॐ श्रीजनार्दनदीपिकायै नमः ॐ सुगन्धवयवाय नमः ॐ चारुरङ्गमलदीपिकाय नमः जवज्राङ्कुशब्दाङ्कमृदुपादतलाञ्चितायै नमः ॐ तारकारनखरकायै नमः ॐ प्रवाळमृदुलाङ्गुल्यै नमः ॐ कूर्मोपमेय पादोर्ध्यभागायै नमः ॐ शोभनपार्षिणकायै नमः ॐ वेधार्तभावतत्पघ्ना लोकाराध्याङ्घ्रिपञ्जकायै नमः ॐ आनन्दबुद्भुदाकार सुगुल्फायै नमः ॐ परमणाकुणाय नमः ॐ तेजहस्रियोज्वल द्रुतपादाङ्गुले सुभाषितायै नमः ॐ मीनकेतनतूणीर चारु झंझू विराजिताये नमः ओम ककुत्व ज्ञान युग्माढ्याये नमः ओम स्वर्णरंभा बसक्तिकाये नमः ओम विशाल जनघनाने नमः पीनशुश्रुश्रोण्ये नमः ॐ मणिमेखलायै नमः ॐ भोजनाभिकाये नमः ॐ भास्वद्भलिचरितृकाय नमः ॐ चारुजगत्पूर्णमहोधर्ये नमः ॐ नववल्लीरोमराघ्ये नमः ॐ सुधाकुम्भायुततःसञे नमः ॐ कल्पमालानि भुजाये नमः ॐ चन्द्रखण्डनकाञ्चिताय नमः ॐ सुप्रवास्याङ्गुलीन्यस्तमहारथाङ्गुलीयकायै नमः ॐ नवारुण नवारुणप्रवालाभपाणिदेश समञ्चिताय नमः ॐ अम्भुकण्ठे नमः ॐ सुजुभुखाये नमः ॐ बिम्भोष्ठे नमः ॐ कुदन्तयतयुचे नमः ॐ कारुण्यरसनिष्यन्देत्रद्रध्ययसुखशोभिताय नमः मुक्ताशुचिस्मिताय नमः ॐ चारुचाम्पेयनिभनाशिकाय नमः ॐ दर्पणकारविपुलकलपोलाद्वितीयाञ्चिताय नमः ॐ अनन्तार्कप्रकाशोऽध्यण्मणिताटङ्कशोभिताय नमः ॐ कोटिसूर्याग्निशङ्काश नानाभूषणभूषिताये नमः ॐ सुगन्धवदनाय नमः सुग्रुवे नमः ॐ आर्तचन्द्रललाटिकाय नमः ॐ पूर्णचन्द्रननाय नमः ॐ नीलकुटिलालकशोभिताय नमः ॐ सौन्दर्यसीमाय नमः ॐ विलसत्सकस्तूरितिलकोज्ज्वलाय नमः ॐ दग्धगाय मानोध्यन्मणि सीमन्थभूषणाय नमः ॐ ज्याज्वल्याय मानसप्रधन्नत दिव्यचूडावताशङ्कायै नमः ॐ सूर्यार्धचन्दविलसत् भूषणञ्चि वेणिकायै नमः ॐ अत्यर्कानल तेजोधिमणिकञ्चुकधारिण्यै नमः ॐ सत्रत्काञ्चितविद्योत विद्युत्कुञ्जाभस्याटिकायै नमः ॐ नानामणि गणाकीर्णहेमाङ्गदभूषितायै नमः ॐ कुङ्कुमागरुकस्तूरीदिव्यचन्दनचर्चितायै नमः ॐ शोचितौज्झल्याय विविधविचित्रमणिहारिण्यै नमः ॐ आसङ्ख्येयसुखस्पर्शय सर्वातिशयभूषणाय नमः ॐ मल्लिकापारिजाताधि दिव्यपुष्प स्रगञ्चिताय नमः ॐ श्रीरङ्गनिलयाय नमः ॐ पूज्याय नमः ॐ दिव्यदेशशोभितायै नमः इति गोधादेवी अष्टो त्रसितनामावलिः सम्पूर्णम्